आक्कोणनायकीं च पातारं कमलालयोः शुक्रवारे श्रीयुक्तार्चनमदविषयन्नाभं हरिः ओम् रण्यवर्णामरिणीं सुन्ददां चन्द्रामरन्महीं लक्ष्मीं छादवेदो मापः तामजातवेदो लक्ष्मीं मनोगामनीं शारण्यं देय कामशम्भूतपुरुषाणहम् अश्वपूरुषां रघुमत्याः निनादप्रमोदिनीं श्रियं देवे वक्मे श्रीमादेवी चिदताः कांसोऽस्मिन्निरण्यप्राः रामत्रां जलदिं तपेन्दिं तप्मे स्थितां पद्मनां भव्ये श्रियं चन्द्रां प्रभासां दशां ज्वलन्तीं तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं सदां त्वाम्नेः आदित्यवर्णदक्षोदस्मनः दशबलां दशान्दमायान्द्राख्यवाक्या लक्ष्मीः वैदमां देशकीर्तिं मन्ना सह प्रादुर्दर्शकं ददातु मे शुद्धभाषामलां ज्येष्ठां लक्ष्मीः प्रबुधं सर्वं निर्विघ्नात् अन्तद्वारां दुरादशामित्रपुष्टां दक्षिणीः ईश्वरीगं सर्वभूतानां त्वामेवोत्पद्ये श्रियं मनः कामाबुधिं वासः सत्यमधीमहे ऋणामृपन्यश्रेदामि सह कर्तमेन प्रजाबुधामयि समदत्तमा श्रियं वासे मे कुले वादमानीः आवासुस्ति क्लीवासमे गृहे निषदेवी मातरं श्रियं वासमे कुले अत्रामुष्कर्णीं वृष्टिं मिथ्यामत्मानीः चन्द्रामरन्महीं लक्ष्मीं छादवेदो मापः अत्रामुष्कर्णीं वृष्टिं स्वर्णामि मालिनीः सूर्यामरन्महीं लक्ष्मीं जातवेदो मापः तामजातवेदो लक्ष्मीं मनोगामिनीः यस्याम स्वस्वान्देयं पुरुषाणं पद्मप्रिये पत्नी पद्मस्ते पद्मालये नायदाक्षे विश्वप्रिये विष्णुमनोनुकूले उत्पादमये सन्निधत्ताः श्रिये जातश्रियाणि श्रियं वसानां भवन्ति सन्ति सर्वे श्रेयदस्यं ददाति सन्दत्तं शावर्तत्तं सन्दत्तं दीदे एवं यदाः ॐ महादेव्यै च विद्महे विष्णुवत्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् सविष्कुङ्गु ओम महादेव्यै च विद्महे विष्णुवत्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् हे महालक्ष्मी सकलसौभाग्यमेदे दावयाय नमः कावेरी उदीच प्राहरवात् आह्वाननायक्याय मङ्गलायै नमः அழைத்து வாழ்விப்பவள் கடாட்சமென்றும்